ओम शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत् गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। ओम सरल संस्कृतगीताश्रवणाय सर्वेषां स्वागतम्। इदानीं वयं भगवद्गीतायाः सप्तदशाध्यायं पठामः। सप्तदशाध्याये 22तमश्लोकः समाप्तः। अत्र किं दृष्टं? दानविषये त्रयः श्लोकाः पठिताः अस्माभिः। दानविषये सात्विकं दानं कथं वर्तते, राजसं दानं कथं वर्तते, तामसं दानं कथं वर्तते इति। एतावत्पर्यन्तं किं दृष्टम् अस्माभिः? अष्टादश सप्तदशाध्याये प्रथमं आहारात् आरभ्य आहारविषयं स्वीकृत्य आहारविषये सात्विकम् सात्विकः आहारः कीदृशः भवति, राजस आहारः, एवमेव तामस आहारः इत्यादीनि तत्र वर्णितानि। अथवा सात्विकजनानाम् आहारः कीदृशः भवति, राजसजनानाम् आहारः कीदृशः भवति, तामसजनानाम् आहारः कीदृशः भवति। तत्र तत्र आहारविषये तु फलम् आहारविषये फलं सम्यक् अस्ति वा न वा इति वयं ज्ञातुं शक्नुमः। आहारविषये यदि सात्विकाहारं स्वीकुर्मः चेत् तदानीं सर्वं भोजनानन्तरमपि तत्र उदरशान्तिः भवति। उदरं न गुडगुडायते। अतः उदरशान्तिरेव अस्माकं शान्तिरपि। एवं भोजनविषये अथवा आहारविषये वयं तस्य फलं अवश्यं द्रष्टुं शक्नुमः। परन्तु यज्ञविषये, दानविषये, तपसः विषये यज्ञं करोमि, यज्ञस्य आचरणानन्तरम् अत्र किं भवति? शास्त्राणाम् अनुसारेण यदि सम्यक् विधिपूर्वकं यज्ञः आचरितः चेत् किमपि पुण्यं भवति इति। पुण्यं केन रूपेण तिष्ठति इत्युक्ते तत्र किमपि अपूर्वरूपेण तिष्ठति। अपूर्वम् इति वदन्ति। यज्ञः क्रियते, अथवा अहं यज्ञं करोमि, अथवा तपः आचरामि, अथवा दानं करोमि। झटिति पुण्यं लब्धं वा न वा इति कथं ज्ञातुं शक्नोमि? न ज्ञातुं शक्नोमि। तत्र कश्चित् लोपः अपि भवितुं शक्यते। लोपः अपि तत्र लोपस्यापि सम्भावना वर्तते। कथं? यज्ञविषये काचित् विधिः वर्तते, साङ्गोपाङ्गमिति वदामः। स अङ्ग उपाङ्ग इति। अङ्गः अङ्गानि अङ्गानि इत्युक्ते समये एते एते सम्भाराः प्राप्तव्याः। एतानि द्रव्याणि तत्र सम्पादनीयानि, अथवा स्थापितव्यानि, अथवा एतावत् धनं दातव्यमिति वा। अन्यत्र विधिविषये इत्युक्ते एवं करणीयम्। अस्य मन्त्रस्य अनन्तरम् अयं मन्त्रः, अस्य मन्त्रस्य अनन्तरम् अयं मन्त्रः, एवं प्रथमं गणेशपूजा इति, अनन्तरं च नवग्रहाणां पूजा, अनन्तरं च काचिदन्या पूजा इत्येवम् इति कर्तव्यता इति वदन्ति मीमांसाशास्त्रे। इति कर्तव्यता इत्युक्ते प्रोसीजर् इति, एवं करणीयमिति। एवं तत्र प्रोसीजर् भवति। एवमेव मन्त्रलोपः भवितुं शक्यते। मन्त्रलोपः, क्रियालोपः। अत एव वयं सन्ध्यावन्दनसमये अपि सन्ध्यावन्दनसमयेन देवतार्चनसमये वयं किं कुर्मः? मन्त्रहीनं, क्रियाहीनं, भक्तिहीनं जनार्दन इति वदामः। मन्त्रहीनं, क्रियाहीनं, भक्तिहीनं जनार्दन, यत्पूजितं मया देव परिपूर्णं तदस्तु ते। यत् मया पूजितं अन्यमनस्कतया, न तु अनन्यमनस्कतया, परन्तु अन्यमनस्कतया। मम मनः अन्यत्र धावति, मम मनः अन्यत्र सर्वत्र भ्रमणं कृत्वा अन्ते आगच्छति। पूजा आरम्भसमये तत्र पूजाम् आरभ्य अनन्तरं मनः इतस्ततः भ्रमति। अनन्तरं अनन्तरे अथवा पूजायाः अन्तिमसमये तदानीं पुनः आगच्छति। ओं तत्सत् ब्रह्मार्पणमस्तु इति। इत्येवं मनः चित्तशुद्धिः न भवति, अर्थात् भावशुद्धिः न भवति, द्रव्यशुद्धिः न भवति, मन्त्रशुद्धिः न भवति। इत्येवं लोपाः, क्रियालोपाः भवितुं शक्यन्ते, भवितुमर्हन्ति। अतः किं करणीयम् एतेषां विषये?
अपूर्वम् अपूर्वमिति मया उक्तं खलु। अपूर्वम् इत्युक्ते पुण्यं केन रूपेण तिष्ठति इत्युक्ते अपूर्वरूपेण तिष्ठति। अपूर्वं कुत्र वर्तते इत्युक्ते अस्माकं पुण्यराशिः वर्तते। अस्माकं पुण्यराशिः कश्चित् पुण्यराशिः वर्तते। तत्र पुण्यराशौ तत्र ऐड् कृत्वा वर्तते। बैंक बैलेंस वत् तत्र पुण्यराशौ तत्र एडिशन कृत्वा तत्र वर्तते। मरणानन्तरं यदि यदा अहं स्वर्गं वा अन्यं लोकं वा गच्छामि तदा तस्मिन् लोके मम पुण्यराशि कियान् वर्तते तदनुसारेण एव मम सुखानि तत्र भवन्ति इति अस्माकं निश्चयः खलु। अतः दृष्टविषये आहारविषये दृष्टं फलं, परन्तु यज्ञविषये वा दानविषये वा इत्यादि विषयेषु फलं दृष्टं नास्ति। अत एव किं करणीयम्? अत एव किमपि अन्यत् किमपि करणीयम्। यदि कश्चित् लोपः भवति चेत् यथा वयं सन्ध्या पूजासमये किं वयं वदामः क्षमायाचना श्लोकं वदामः। क्षमायाचना इत्युक्ते इदानीमेव मया उक्तः खलु श्लोकः मन्त्रहीनं क्रियाहीनं भक्तिहीनं जनार्दन इति। एवमेव ओम तत्सद् इति शब्दाः प्रयुज्यन्ते। ओम तत्सद् इति अस्माकं कक्षायामपि अहं किं करोमि समापनसमये अहम् ओम तत्सद् इति वदामि खलु। ओम तत्सद् ब्रह्मार्पणमस्तु इति वदामि। एवमेव सर्वेषु कार्येषु अपि मुख्यतया यज्ञादिकार्येषु न केवलं यज्ञादिकार्येषु वयं यदा अनुदिनं सन्ध्यावन्दनं कुर्मः सन्ध्यावन्दनसमये अपि ओम इत्येव आरभ्यते। सर्वे मंत्राः तत्र ये वेदमन्त्राः तत्र दृश्यन्ते वेदमन्त्राः सर्वेपि यदा मंत्राणां पठनसमये ओम इति ओम इत्येव वदामः। ओम ओम इत्येकाक्षरं ब्रह्म इत्येवं वदामः। अथवा ओम अपवित्रः पवित्रो वा सर्वावस्थाङ्गतो वा इति वा कस्यचित् कर्मणः आरम्भसमये ओम इत्युक्त्वा एव आरम्भं कुर्मः। एवम् अस्माकं भवति। अस्माकं व्यवस्था वर्तते। कस्मात् कारणात् इत्युक्ते यत्र यदि कश्चित् क्रियालोपः वर्तते चेत् तस्य दोषपरिहारः भवतु इति। दोषपरिहारार्थम् अत्र शङ्कराचार्याणां भाष्ये वैगुण्यपरिहारार्थम् इति वदन्ति। वैगुण्यम् इत्युक्ते गुणः विगतः गुणः विगुणः इति। विगतः गुणः विगुणः इति। विगुणस्य भावः वैगुण्यम्। वैगुण्य परिहारार्थं वयम् ओम तत्सत् इति वदामः। साद्गुण्य संपादनार्थं सद्गुणः इत्युक्ते यदि सम्यक् काचित् क्रिया निर्वर्तिता चेत् सद्गुणः इति वदामः। न तु विगुणः अपि तु विगुणं न सद्गुणं कर्म इति। साद्गुण्य प्राप्त्यर्थं वैगुण्य परिहारार्थम् इति सर्वे व्याख्याकाराः लिखितवन्तः। एवं दोषपरिहारार्थं सिंपल सरल भाषायां दोषपरिहारार्थं गुण आधानार्थमिति। दोषपरिहारार्थं गुणस्य आधानार्थम् ओम तत्सत् इति वदामः। तदेव श्रीकृष्णः वदति। एतावत्पर्यन्तं यज्ञविषये दानविषये एवमेव यज्ञदान तपसः विषये उक्तवान् खलु। एतेषां साधनार्थम् अथवा दोषपरिहारार्थं गुणस्य आधानार्थं च अथवा दोषपरिहारार्थम् इत्येव अलम्। इदानीं किं करणीयम् इत्युक्ते ओम तत्सदिति इति त्रयः शब्दाः सन्ति। ओम इति शब्दः, तत् इति शब्दः, सत् इति शब्दः। यदा वयम् ओम तत्सत् इति वदामः तत्र त्रयः शब्दाः सन्ति। ओम तत् सत् इति। एतेषां शब्दानां प्रयोगः। एते त्रयः शब्दाः अपि परब्रह्मवाचकाः शब्दाः इति ज्ञातव्यम्। परब्रह्मवाचकाः अस्माकम् उपनिषत्सु वेदमन्त्रेषु च उपनिषत्सु किं दृश्यते? ओम इत्येकाक्षरं ब्रह्म इति दृश्यते। ओम इत्येकाक्षरं ब्रह्म इति ओम इति शब्दः एव ब्रह्म निर्दिशति। सः शब्दः एव सगुणं ब्रह्म निर्दिशति, निर्गुणं ब्रह्मापि निर्दिशति। निर्गुणं ब्रह्मापि निर्दिशति, सगुणं ब्रह्मापि निर्दिशति। एवमेव तत् शब्दः अपि सगुणं ब्रह्म निर्दिशति, निर्गुणं ब्रह्म निर्दिशति। तत् इति। एवमेव सत् इति शब्दस्य अर्थः सत् इत्युक्ते सत्यं ज्ञानम् अनन्तं ब्रह्म इत्यत्र सत् शब्दस्य अर्थः कः? यत्
त्रिकालाबाध्यं वर्तते। त्रिषु कालेषु अपि अबाध्यं वर्तते। अबाध्यम् इत्युक्ते बाधितं न भवति। वयं सर्वे बाधिताः भवामः। अस्माकं सर्वेषामपि त्रिविध परिच्छिन्नानि सन्ति। वयं सर्वेपि देशेन परिच्छिन्नाः। देशेन परिच्छिन्नाः इत्युक्ते अहमिदानीम् अत्र स्थितोऽस्मि, न तु लण्डन् नगरे। लण्डन् किमर्थम्? अन्य कस्यचित् मित्रस्य गृहे इति चिन्तयतु। लण्डन् इदानीम् अत्यन्तं दुष्करं स्थानं जातम्। अहमिदानीम् अत्र अस्मि, अन्यत्र नास्मि इति देशेन परिच्छिन्नः। कालेन परिच्छिन्नः इत्युक्ते कालेन अहम् अस्मिन् समये अस्मि, न तु 18 शतके वा 22तमशतके वा न भविष्यामि। एवमेव काले एतत् कालपरिच्छिन्नत्वम्। एवमेव वस्तुपरिच्छिन्नत्वम्। अहं कश्चित् शरीरेन्द्रियसङ्घातः। अहम् इत्युक्ते यदा यद्यपि जीवः अनन्तः, जीवः न जायते म्रियते वा इत्येवं वर्तते, परन्तु शरीरदृष्ट्या यदा अहम् इति अहङ्कारमाश्रित्य वदामि, तदानीं किं भवति? अहम् इदानीम् अस्मि, अस्मिन् रूपे अस्मि, न तु अन्यस्मिन् रूपे अस्मि। अहं कश्चित् अरविन्दराव् इति अस्मि, न तु अन्यस्मिन् रूपे अस्मि। एवं देशपरिच्छिन्नत्वं वर्तते, कालपरिच्छिन्नत्वं वर्तते, वस्तुपरिच्छिन्नत्वं वर्तते। परन्तु एकमेव वस्तु, एकं सत् वस्तु सर्वदा अस्ति। तदेव भूत भविष्यत् वर्तमान सर्वेषु कालेषु यद्भूतं यच्च भव्यम् इति वयं पठामः खलु तत्र मन्त्रे। यद्भूतं यच्च भव्यम् इति, यत् भूतं भूतकाले वा इदानीन्तनकाले भविष्यति काले सर्वेषु कालेषु यत् वर्तते तदेव सत् इति। त्रिकालेषु अपि अबाध्यं। वयं सर्वे बाधिताः। बाधा इत्युक्ते निर्गताः इत्येव। बाधशब्दस्य कश्चित् अर्थः वर्तते। बाधा इत्युक्ते रज्जुं दृष्ट्वा वयं तत्र रज्जु इति न झटिति न पश्यामः, परन्तु अरे सर्पः अस्ति इति पश्यामः। यदा सम्यक् रज्जुज्ञानं जायते तदा किं भवति? सर्पज्ञानं बाधितं भवति इति वदामः। सर्पज्ञानं नेगेटेड् इति वदामः। एवं वयं सर्वेपि नेगेटबल जनाः, परन्तु ब्रह्म एकमेव वस्तु, तत् नेगेटबल न भवति इत्येवं तत्। एवं त्रयः शब्दाः अपि ब्रह्मवाचकाः शब्दाः इति अत्र द्रष्टव्यः। एवम् अत्र अनन्तरश्लोके, अर्थात् 23तमश्लोके तत्र त्रयाणां शब्दानां उल्लेखनं वर्तते। अनन्तरं च ओम् शब्दस्य प्रयोगः, तत् शब्दस्य प्रयोगः, ओम् तत् सत् शब्दस्य प्रयोगः अनन्तरश्लोकेषु दृश्यते। इदानीं वयं 23तमश्लोकं पठामः। श्रीनिवास कृपया पठतु। एव आचार्य। ॐ तत्सदिति निर्देशो ब्रह्मणस्त्रिविधः स्मृतः। ब्राह्मणास्तेन वेदाश्च यज्ञाश्च विहिताः पुरा। उत्तमम्। ओम तत् सत् इति निर्देशः। ओम तत् सत् इति निर्देशः ब्रह्मणः त्रिविधः स्मृतः इति। अत्र ब्रह्मणः निर्देशः ओम तत् सत् इत्येवं प्रकारेण त्रिविधः स्मृतः इति अन्वयः। ब्रह्मणः निर्देशः ओम तत् सत् इति त्रिविधः इत्युक्ते त्रिप्रकारः स्मृतः। स्मृतः इत्युक्ते शिष्टैः प्रतिपादितः अथवा वेदे प्रतिपादितः अथवा स्मृतिषु प्रतिपादितः इत्येव, शास्त्रेषु प्रतिपादितः इति। त्रिविधः प्रतिपादितः। तेन किं? ब्राह्मणाः तेन वेदाश्च वेदाः च यज्ञाः च विहिताः पुरा इति। पुरा पुरा इत्युक्ते सृष्ट्यादौ। पुरा इत्युक्ते न तु कस्मिंश्चित् काले इति न। सृष्टिः अनादिः इति अस्माकं सिद्धान्तः खलु। अत्र एषा व्यवस्था अपि अनादिः एव। एषा व्यवस्था अपि अनादिरेव। अत एव पुरा पुरा सृष्ट्यादौ ब्रह्मणा एवं विहिताः। विहिताः इत्युक्ते निर्मिताः। के? ब्राह्मणाः, वेदाः, यज्ञाः एवं निर्मिताः इति। अत्र इदानीं पश्यामः ओम तत् सत् इति। ओम शब्दस्य व्याख्यानं वयं तत्र माण्डुक्योपनिषत्
भाष्ये वयं पश्यामः शङ्कराचार्याणां भाष्ये तत्र ओम शब्दस्य व्याख्यां वयं पश्यामः अ उ म इति त्रयाणां वर्णानां मेलनेन ओम इति भवति। ओम शब्दः परब्रह्मवाचकमिति। तत्र जागृतावस्था जागृतावस्था स्वप्नावस्था सुषुप्त्यवस्था एवमेव तदनन्तरमपि तुरीयावस्था इति वदामः। तत्र तत्र तुरीये तत्र व्यवस्थितं भवति इति। एवं अस्ति खलु। एवमेव भूतभविष्यद्वर्तमानकालेषु इति एवमेव अस्माकं सर्वोऽपि शब्दप्रपञ्चः सर्वोऽपि दृश्यप्रपञ्चः सर्वमपि अत्र निर्दिष्टमस्ति इति। एवं तत्र व्याख्या वर्तते। मयापि द्वित्रिवारं पूर्वम् उक्तमिति मन्ये। तत्र ओम शब्देन ब्रह्म निर्दिश्यते इति। ओम ओम इति ब्रह्म ओम इत्येकाक्षरं ब्रह्म इत्यादि वाक्यानि तत्र उपनिषत्सु वयं पश्यामः। एवमेव तत् तत् इत्यपि तत्त्वमसि इति अत्यन्तं प्रसिद्धं वाक्यं सर्वे वयं जानीमः तत् त्वमसि इति। तदेव सौम्य तत् तदेव सौम्य न सदैव सौम्ये सत् सद्विषये सदैव सौम्ये इत्यग्र आसीत् इति तत्त्वमसि इति प्रसिद्धं वाक्यम्। एवमेव अन्यानि वाक्यान्यपि सन्ति। सत् इति अपि बहुत्र वर्तते। सदेव सौम्ये इदमग्र आसीत् इति। सत् सत् इत्युक्ते त्रिकालाबाध्यं सत्यं। सत्यम् इत्युक्ते यत् सर्वेषु कालेषु वर्तते। एक्सिस्टेन्स् इति वदामः खलु तत्। ओम तत्सदिति निर्देशः। निर्देशः इत्युक्ते एवं डेसिग्नेशन् इति आङ्ग्लभाषायां वदामः खलु। ब्रह्म निर्देशक शब्दाः ब्रह्म निर्देशक इत्युक्ते ब्रह्मवाचक इति ब्रह्मवाचकशब्दाः इत्येवं त्रयः अपि एवं निर्देशः ब्रह्मणः ब्रह्मण इति षष्ठी एकवचनं ब्रह्म ब्रह्म ब्रह्मशब्दस्य ब्रह्मणः त्रिविधः त्रिप्रकारः ब्रह्म नाम निर्देशः त्रिप्रकारः अस्माकं वेदेषु दृष्टः अथवा दर्शितः इति। एवं ब्राह्मणाः तेन वेद तेन तेन इत्युक्ते तेन निर्देशेन इति। तेन इति शब्दः निर्देशः इति शब्देन युज्यते। ब्राह्मण तेन तेन निर्देशेन by that indication इति by that designation इति इत्येवं तेन निर्देशेन ब्राह्मणाः ब्राह्मणाः इत्युक्ते के ऋत्विजः सर्वेपि वेदाश्च वेदाश्च इत्युक्ते वेदेषु विधि वर्तते खलु। एवं करणीयम् एवं न करणीयम् इति विधिः वर्तते। कथं करणीयम् इति विधिः वर्तते। एवं कर्ता एकत्र विधिः एकत्र। ब्राह्मणाः इत्युक्ते कर्तारः। एते जनाः कर्तारः खलु। यज्ञकर्तारः यज्ञं तत्र कश्चित् ऋग्वेदं पठति कश्चित् यजुर्वेदी भवति कश्चित् सामवेदी भवति इत्येवं सर्वे चत्वारः वेदाः चत्वारः ऋत्विजः अपि अनन्तरं च अन्ये ऋत्विजः अपि तत्र भवन्ति। एवम् अष्टादशोक्तम् इति वदन्ति। अष्टादशोक्तम् इत्युक्ते अष्टादश ऋत्विजः तत्र यज्ञेषु भवन्ति इति वयं पश्यामः। एवं ऋत्विजः कर्तारः। एवमेव वेदाश्च वेदाः इत्युक्ते तत्र वेदेषु विहितं खलु। एवं करणीयम् एवं न करणीयम् इति। एवम् अनन्तरं च यज्ञाश्च यज्ञाः इत्युक्ते कर्माणि। कर्ता विधि कर्माणि सर्वाण्यपि अत्र दृष्टानि इति। कर्माणि च विहिताः इत्युक्ते निर्मिताः पुरा निर्मिताः इति अत्र विषयः। निर्मिताः इत्युक्ते एषा व्यवस्था कृता इति। इत्येवं व्यवस्था कृता इति। अत्र सुलभश्लोकः इति मन्ये। ओम तत्सदिति निर्देशः। ओके ब्रह्मणस्त्रिविधः स्मृतः ब्राह्मणाः तेन निर्देशेन वेदाश्च वेदाः इत्युक्ते विधिः यज्ञाश्च विहिताः पुरा। तत्र शङ्कराचार्याणां व्याख्याने वा मधुसूदनाचार्याणां व्याख्यायां किं वर्तते एवमेव तदेव ब्राह्मणाद्याः कर्तारः वेदाः करणानि यज्ञाः कर्माणि तेन ब्रह्मणो निर्देशेन पुरा विहिताः प्रजापतिना तस्माद् यज्ञादि सृष्टिहेतुत्वेन तद्वैगुण्यपरिहारसमर्थः इति। वैगुण्यपरिहारार्थमिति तद् वैगुण्यं यत् भवति तत्र तस्य वैगुण्यस्य परिहारार्थम् एते शब्दाः प्रयोक्तव्याः इत्येवम्। अनन्तरश्लोकं पठतु श्रीनिवास। तत्रैव आचार्य
तस्मात् ओमित्युदाहृत्य तस्मादोमित्युदाहृत्य यज्ञदानतपः क्रियाः प्रवर्तन्ते विधानोक्ताः सततं ब्रह्मवादिना। पदविभागः तस्मात् ओम इति उदाहृत्य यज्ञदानतपः क्रियाः इति एक एव शब्दः। यज्ञश्च दानं च तपश्च मिलित्वा यज्ञदानतपांसि इति। यज्ञश्च दानं च तपश्च त्रयः अपि यज्ञदानतपांसि तान्येव क्रियाः इत्युक्ते कर्माणि। यज्ञदानतपांसि एव कर्माणि इति। क्रियाः इत्युक्ते कर्माणि। यज्ञदानतपक्रियाः प्रवर्तन्ते विधानोक्ताः सततं ब्रह्मवादिनां। ब्रह्मवादिनाम् इति एक एव शब्दः। ब्रह्मवादिनः इत्युक्ते कः अर्थः? ब्रह्मशब्दस्य अत्र परब्रह्मवाचकं न भवति। परब्रह्मणि परब्रह्म इत्युक्ते सत्यं ज्ञानमनन्तं ब्रह्म इत्यत्र केवलं ज्ञेयं ब्रह्म। तत्र किमपि कार्यं नास्ति। तत्र ज्ञेयब्रह्मणि किं ज्ञेयं ब्रह्म इति वदामः खलु। ज्ञेयम् इत्युक्ते इंटेलेक्चुअली इट हैज टू बी कॉम्प्रिहेंडेड इति। इत्येवं ज्ञेयं ब्रह्म। अत्र तु ब्रह्म इत्युक्ते अत्र वेदः एव। ब्रह्मशब्दस्य अनेके अर्थाः सन्ति खलु। सन्दर्भानुसारेण अत्र वेदः इति स्वीकरणीयः। वेदवादिनाम् इति शङ्कराचार्याः लिखन्ति। वेदवादिनाम् इति लिखन्ति। ब्रह्म वेदं वदितुं शीलम् अस्य इति वेदवादी अथवा ब्रह्म वदितुं शीलम् अस्य इति ब्रह्मवादी इति शब्दः। गुणी शब्दवत् ब्रह्मवादिनाम् इति षष्ठी बहुवचनं भवति। ब्रह्मवादिनां किं भवति? यज्ञदानतपःक्रियाः एवं भवन्ति। ब्रह्मवादिनां यज्ञदानतपःक्रियाः एवं भवन्ति। ब्रह्मवादिनां यज्ञरूपकर्माणि दानरूपकर्माणि अथवा दान तपः तपोरूपकर्माणि च एवं भवन्ति इति। एवं भवन्ति तेषां कर्माणि एवं भवन्ति इति। तस्मात् ओम इति उदाहृत्य एकैकं शब्दः ब्रह्मवाचकं खलु। यो एकं किम् ओम इति शब्दः ब्रह्मवाचकं, तत् इति शब्दः ब्रह्मवाचकं, सद् इति शब्दः ब्रह्मवाचकम्। अतः एकेन शब्देनापि वयं कर्तुं शक्नुमः, फलं प्राप्तुं शक्नुमः इति। अर्थात् दोषपरिहारः भवति इति। एवं तस्मात् ओम इति उदाहृत्य ओम इति शब्दम् उच्चार्य। उदाहृत्य इत्युक्ते उदाहरणम् इति एग्जाम्पल् इति न। उदाहृत्य इत्युक्ते उत् आह्रियते इति खलु। आहृत्य उदाहृत्य इति अर्थात् उच्चार्य। ओम इति शब्दम् उच्चार्य किं भवति तत्र? उच्चारणानन्तरं उच्चारणेन यज्ञदानतपःक्रियाः प्रवर्तन्ते। एतानि सर्वाण्यपि कर्माणि खलु। यज्ञमिति कर्म, यज्ञः इति कर्म, दानमपि कर्म, तपः अपि कर्म। एतानि कर्माणि सर्वाण्यपि प्रवर्तन्ते अर्थात् निर्वर्त्यन्ते जनैः। अर्थात् ऋत्विजानां विषयः पूर्वश्लोके आगतः खलु। ऋत्विजः एतानि कर्माणि कुर्वन्ति, अनुतिष्ठन्ति इति एव। प्रवर्तन्ते विधानोक्ताः। विधानेन उक्ताः। विधानम् इत्युक्ते अत्र शास्त्रविधिः एव। शास्त्रेषु चोदिताः, उक्ताः, विहिताः, डिफाइन्ड अथवा they are ordained इति वा वक्तुं शक्नुमः। शास्त्रेषु विधानोक्ताः। विधानोक्ताः इत्युक्ते विधिः एवं वर्तते इति। विधि विधानम् इति वदामः खलु। विधानोक्ताः एवं विधिः एवं करणीयम् इति विधानम् उक्तमत्र। प्रवर्तन्ते विधानोक्ताः अर्थात् ते सर्वेपि यत् शास्त्रे विहितं तेनैव प्रकारेण ते कुर्वन्ति इति। ब्रह्मवादिनः किं कुर्वन्ति? ब्रह्मवादिनः यत् शास्त्रे विहितं वर्तते, यथा शास्त्रे विहितं वर्तते तथैव कुर्वन्ति। शास्त्रोक्तविधिं न त्यजन्ति इति अत्र स्वीकरणीयः। वयम् अत्र अस्माकं देवतार्चनसमये वा सन्ध्यावन्दनसमये वा सर्वत्र वयं पश्यामः। यत्र यत्र वेदमन्त्राः आगच्छन्ति तत्र ओम ओम इति उच्चार्य एव मन्त्रः अग्रे प्रवर्तते। एवं भवति। समाप्तिसमये अपि ओम तत्सदिति ओम तत्सद्ब्रह्मार्पणमस्तु इति वदामः खलु। एवं सततं ब्रह्मवादिनां ब्रह्मवादी शब्दस्य ब्रह्मवादिनाम् इति एवं
वेदसिद्ध ब्रह्मवादिनः इत्युक्ते किं? वेदसिद्धान्तस्य आचार्याः इति वा, वेदसिद्धान्तस्य बोद्धारः इति वा इति वक्तुं शक्यते। वेदवादिनः इत्युक्ते वेदस्य प्रामाण्यं न केवलम् अङ्गीकुर्वन्ति परन्तु वेदस्य प्रचारं कुर्वन्ति, वेदाध्यापनं कुर्वन्ति इति वेदवादिनः। एवम्। अनन्तरश्लोकं पठतु श्रीनिवास। तथैव श्रीनिवास। श्री हम्म, तदित्यनभिसन्धाय फलं यज्ञतपः क्रियाः दानक्रियाश्च विविधाः क्रियन्ते मोक्षकाङ्क्षिभिः। तत् इति अनभिसन्धाय फलं, फलम् अनभिसन्धाय इति, फलम् अनभिसन्धाय, अनभिसन्धाय फलं यज्ञतपः क्रियाः, एक एव शब्दः, यज्ञक्रियाः तपः क्रियाः इति, अथवा यज्ञकर्माणि तपः कर्माणि इति, यज्ञतपः क्रियाः इति। यज्ञतपः क्रियाः दानक्रियाश्च, दानकर्माणि, दानक्रियाः च विविधाः क्रियन्ते मोक्षकाङ्क्षिभिः इति एक एव शब्दः, मोक्षं काङ्क्षते इति मोक्षकाङ्क्षी, मोक्षकाङ्क्षिभिः इति तृतीय बहुवचनं। मोक्षकाङ्क्षिभिः क्रियन्ते, एतानि कर्माणि क्रियन्ते। कथं क्रियन्ते? तत् इति शब्दस्य उच्चारणेन इति। तत् शब्देन निर्दिष्टं ब्रह्म, तत् शब्देनापि ब्रह्म निर्दिश्यते इति उक्तं खलु। तत् सत्यं, तदेव तत् त्वमसि इति वाक्येषु एतत् सर्वमिति तदेव इति भावनया इति व्याख्यासु लिखितम् अस्ति। किं तत् इति शब्दस्य कस्मात् निर्देशः इत्युक्ते तत् इत्युक्ते अन्यत्र कुत्रचित् वर्तते, दूरे वर्तते इति न। तत् इति शब्देन तत् इति सर्वत्र वर्तते एव, परन्तु वयं तत् इति व्यवहरामः, केवलं व्यवहारार्थं तत् इति शब्दः वर्तते। यद्यपि तत् वयमपि तत् त्वमसि इति यदा उच्यते तत्र जीवेश्वरयोः अभेदः उच्यते खलु। एवं तत् इति यद्यपि अत्यन्तं सन्निकृष्टं वर्तते, अत्यन्तं सन्निहितं वर्तते, तथापि वयं तत् इति शब्दस्य निर्देशं कुर्मः। एवं तत् शब्देन उपयोगः कः अथवा प्रयोजनं किम् इत्युक्ते तत् इति शब्देन ओ ब्रह्मैव एतत् सर्वम् इति ज्ञातुं, ब्रह्मैव एतत् सर्वं। तत् इति शब्देन कश्चित् द्रष्टा वर्तते, यत् यानि कर्माणि अहं करोमि, यद्यत् कर्म करोमि तत्तदखिलं शम्भो तवाराधनम् इति श्लोकः वर्तते खलु। एवं यानि कर्माणि अहं करोमि तेषां सर्वेषां कर्मणां अधिकारी स एव। न केवलं तत् व्याख्यायाम् अन्यत् श्लोकः अपि, व्याख्या पूर्वश्लोकः अपि उदाहृतः। ब्रह्मार्पणं ब्रह्महविः ब्रह्माग्नौ ब्रह्मणाहुतं ब्रह्मैव तेन गन्तव्यम् इति चतुर्थाध्यायस्य श्लोकः वर्तते खलु। अत्यन्तं प्रसिद्धश्लोकः, ब्रह्मार्पणं ब्रह्महविः ब्रह्माग्नौ ब्रह्मणाहुतम् इति श्लोकः वर्तते खलु। अत्र सर्वत्र ब्रह्मदृष्टिः करणीया इति अत्र विषयः। तत् शब्देन किं, कः तत् शब्दस्य प्रयोजनं किम् इत्युक्ते तत् इति यदा उच्यते अहम्, अहङ्कारस्य न्यूनीकरणार्थम्, अहम् इत्युक्ते किम्, अयं शरीरेन्द्रियसङ्घातः एव, शरीरेन्द्रियसङ्घातः अपि तस्यैव इति। ब्रह्मणः किम् आविर्भूताः पदार्थाः एव खलु पञ्चमहाभूतानि, पञ्चसूक्ष्मभूतानि अपि। पञ्चभूतानां रूपान्तरमेव अयं शरीरः। एवम् इदं शरीरं तत् किं पञ्चभूतानां रूपान्तरमेव। एवं मम इति न किञ्चित् वर्तते। अतः अहङ्कारस्य ममकारस्य निराकरणार्थम् अथवा न्यूनीकरणार्थम् अथवा शिथिलीकरणार्थं तत् तत् इति शब्देन सः अर्थः स्वीकरणीयः इति। सर्वदा सः तत् वर्तते, स एव तत्र द्रष्टा वर्तते, अस्माकं सर्वेषां कर्मणां द्रष्टा, सर्वेषां कर्मणां फलप्रदाता वर्तते इत्येवं बुद्ध्या कर्माणि करणीयानि इति। अन्यद्वाक्यमपि वर्तते, ज्ञात्वा कर्माणि कुर्वीत इत्यपि वर्तते। ज्ञात्वा कर्माणि कुर्वीत इत्युक्ते कश्चित् पुरोहितः आगच्छति, अथवा अर्चकः आगच्छति, मन्त्रान् सः उच्चरति, कार्याणि कारयति।
परन्तु सोऽपि अर्थं न जानाति, यजमानः अपि अर्थं न जानाति। एवं भवन्ति सर्वाणि कर्माणि, अस्माकं सर्वाणि कर्माण्यपि। अतः यद्यपि यजमानः अथवा यजमानी न जानाति, तथापि अर्चकेन अर्थः ज्ञातव्यः भवति। अर्चकः वा पुरोहितः वा भवतु, तेन तस्य अर्थज्ञानम् अपेक्षितं वर्तते। यदि अर्थज्ञानं नास्ति चेत् कस्यापि लाभं महत् फलं नास्ति, अस्माकमपि महत् फलं न भवति इति। एवं तत् इति शब्दः अत्र किं भवति, अत्र कः लोपः इत्युक्ते भावलोपः। भावलोपः। सः किमपि मन्त्रं कश्चित् मन्त्रम् उच्चरति, मन्त्रस्य अर्थं सोऽपि न जानाति, अहमपि न जानामि, भावलोपः। मम मनः अन्यत्र वर्तते। एवं मन्त्रहीनं यद्यपि न भवति, प्रायः सर्वं सम्यक् मन्त्राणाम् उच्चारणं करोति, क्रियाहीनमपि न भवति, परन्तु भावहीनं भवति। एवं विषयः एवं भवति। अतः तत् शब्देन किं भवति इत्युक्ते, तत् शब्देन तत् दोषपरिहारार्थम् इति अत्र विषयः। फलं यज्ञतपः क्रियाः दानक्रियाश्च विविधाः। दानक्रियाश्च विविधाः इत्युक्ते एवमेव यथा यज्ञक्रियाः तपःक्रियाः इति दानक्रियाः अपि, दानकर्माणि च विविधाः। विविधाः दानकर्माणि, दानं विविधं भवति खलु। अनेकेषु देशेषु कालेषु पात्रेषु यद्यपि तत्रापि कश्चित् लोपः भवति चेत् तत् शब्देन तत् सर्वमपि परिहृतं भवति इति अर्थः। यज्ञदानतपःक्रियाः दानक्रियाश्च विविधाः क्रियन्ते मोक्षकाङ्क्षिभिः इत्युक्ते मोक्षस्य काङ्क्षी कः भवति, मुमुक्षुः। मोक्षे इच्छा मुमुक्षा खलु, मुमुक्षा अस्य अस्ति इति मुमुक्षुः। मुमुक्षुभिः, मोक्षकाङ्क्षिभिः इत्युक्ते मुमुक्षुभिः। मुमुक्षुभिः एवमेव क्रियन्ते कर्माणि क्रियन्ते अहङ्कारस्य परिहारार्थम्, अहङ्कारस्य न्यूनीकरणार्थम् इति अत्र विषयः। अद्यापि त्रयः श्लोकाः अस्माभिः पठिताः। तत् अलमिति मन्ये। अत्र कश्चित् प्रश्नः वर्तते वा? धन्यवादः आचार्य। प्रश्नः नास्ति आचार्य। तर्हि समापयामः। हरिः ओम् तत्सत्।